శ్రీ మాతృనుమహ నేను మీ సీతాలక్ష్మి ధవళ మీరందరూ నా ఛానల్ని ఆదరిస్తున్నందుకు చాలా ధన్యవాదములు ఇప్పుడు నేను చదవ చదివబోయే ఈ శ్లోకము పెద్ద మంత్రపుష్పం అంటే పెద్ద పెద్ద దేవాలయాల్లోని యజ్ఞాలు యాగాలు క్రతువులు సత్యనారాయణ స్వామి వ్రతం చేసినప్పుడు అలాంటి అప్పుడు ఈ పెద్ద మంత్రపుష్పాన్ని వేద పండితులు పఠిస్తూ ఉంటారు పెద్దలను అలాంటి आ వినిపిస్తాను మీరందరూ విని ఆ స్వామి विनि మనందరం अनुग्रहा मनन्दरं पात्रलम् गाक ॐ श्रीमहागणाधिपतये नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः ॐ धाता पुरस्ताध्यमुदा जहार शक्रः प्रविद्वान् प्रति चतस्रः तमेवं विद्वान् इह भवति नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशुम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमानित्यं विश्वं नारायणगुंहरिम् विश्वमे वेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्व स्वात्मेश्वरं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्ज्जगत्सर्वं ऋष्यते श्रूयते पिब अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रयन्तं विश्वशंभुवं पद्मकोशप्रतिकाशकं हृदयं चाप्यथोमुखम् अधो निश्चावितस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाते विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तुलं भज्या कोशसन्निभं तस्यान्ते शुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महान्यग्निर्विश्वाचिर्विश्वतोमुखः सौग्रभुग्विभजन्धिष्ठन्नाहारमजरः कविः तिर्यगोध्वमजस्थायि रश्मि यस्तस्य सन्तत सन्तापयति सन्देहमापादतलमस्तकः तस्य मध्ये भन्निशिख अणियोध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारसुकवत्तन्वे पीताभास्वच्चणोपुमा तस्याः मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः परमस्वराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद यो पमायतनं वेदा आयतनवान् भवति असौ वै तपन्नपमायतनम् आयतनवान् भवति योमुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेदा योपामायतनं वेद आयतनवान् भवति चन्द्रमावा पमायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदा आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद यो पमायतनं वेदा आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदा आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदा यो पामायतनं वेदा आयतनवान् भवति पद्यो वा अपामायतनम् आयतनवान् भवति ह्यः पद्यन्यस्यायतनं वेदा आयतनवान् भवति आपो वै पद्यन्यस्यायतनम् आयतनवान् भवति य एवं वेदा ह्योपामायतनं वेदा आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदा आयतनवान् भवति आपो वे संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किं तद्विष्णोर्बलमाहुः का दीप्ति किं परायणम् एको यद्धारयद्देवः रेदसि रोदसी बुभे वातोविष्णोर्बलमाहुः अक्षराब्दी तिरुच्यते त्रिपदार्थाय यद्देवः यद्विष्णोरेकमुत्तमं राजाधिराजाय प्रसह्य साहिने नमो वयं वैश्रवणाय कुर्महे समेकामङ्कामकामाय मह्यम् कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वं ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु तं यज्ञस्तम्भषट्कारस्तमिन्द्रसृगं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वं तथा पापो ज्योतिरसोमृतं ब्रह्म भूर्भुवसुवरोम् ईशानस्सर्वविद्यानाम् ईश्वरस्सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा सदाशिवो ऋषगं सत्यं परं ब्रह्मं पुरुषं कृष्णपिङ्गळम् ओद्धरितं विरोपाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् आकाशात् पतितं तोयं यथा गच्छति सागरं नमस्कारं केशवं प्रधिगच्छति श्रीकेशवं प्रधिगच्छति ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् ॐ कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीप्रचोदयात् ॐ सकलविज्ये च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् ॐ वक्रतुण्डाय विद्महे एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् ॐ अन्भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यप्रचोदयात् ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् ॐ महादेवाय विद्महे रुद्रमूर्तये धीमहि तन्नो शिवः प्रचोदयात् ॐ गोपालाय विद्महे गोपीजनवल्लभाय धीमहि तन्नो गोपालः प्रचोदयात् ॐ अञ्जनीयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् ॐ विष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नषण्मुखप्रचोदयात् ॐ महाज्वालाय विद्महे अग्निमध्याय धीमहि तन्नो अग्निप्रचोदयात् ॐ उग्रनृसिंहाय विद्महे वज्रनखाय धीमहि तन्नो नृसिंहः ॐ क्षीरपुत्राय विद्महे अमृतत्वाय धीमहि तन्नश्चन्द्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे हिरण्यवक्षाय धीमहि तन्नो गरुडप्रचोदयात् ॐ परमहंसाय विद्महे महातत्त्वाय धीमहि तन्नो हंसप्रचोदयात् ॐ शान्ति शान्ति शान्तिः च विधं चतु విష్ణుమూర్తికి చాలా ఇష్టమైన మంత్రపుష్పం ఇది అందుకనే పెద్ద పెద్ద దేవాలయాల్లో చక్కగా సత్యనారాయణ స్వామి వ్రతం అయినప్పుడు ఈ ఈ పెద్ద మంత్రపుష్పాన్ని చక్క చదివి స్వామి తాలూకు అనుగ్రహానికి మనం అందరం పాత్రలు అవుతూ ఉంటాము ఈ చదివే విధానం మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేసి మీ వాల్యుబుల్ కామెంట్స్ కూడా పెట్టండి హరే కృష్ణ హరే కృష్ణ